ते रामानुजाय नमः। अथ पंचमोऽध्यायः। श्रीशुक उवाच नन्दस्त्वात्मने उत्पन्ने जाताह्लादो महामनाः आहूय विप्रान् वेदज्ञान् स्नातः शुचिरलङ्कृतः। नन्दस्त्वात्मज उत्पन्ने जाताह्लादो महामनाः आहूय विप्रान् वेदज्ञान् स्नातः शुचिरलङ्कृतः। वाचित्वा स्वस्तेनं जातकर्मात्मजस्य वै कारयामास विधिवत् पितृदेवार्चनं तथा। धेनूनां नियते प्रादाद् विप्रेभ्यः समलङ्कृते तिलादीन् सप्तरत्नौघः शातकौम्भाम्बरावृतान् कालेन स्नानशौचाभ्यां संस्कारैस्तपसेजया शुध्यन्ति दानैः सन्तुष्ट्या द्रव्यान्यात्मात्मविद्या सौमङ्गल्यगिरो विप्राः सूतमागधवन्दिनः गायकाशजगुर्नेतुर्भेर्यो दुन्दुभयो मुहुः। व्रजः सम्मृष्ट संसिक्तद्वाराजिरगृहान्तरः चित्रध्वजपताकास्रक् चैलपल्लवतोरणैः गावो वृषा वत्सतरा हरिद्रा तैलरूषिताः विचित्रधातुबर्हस्रक् वस्त्रकाञ्चनमालिनः महार्हवस्त्राभरणकञ्चुकोष्णीशभूषिताः गोपा समाययुराजन् नानोपायनपाणयः। गोप्यश्चाकर्ण्यमुदिता यशोदायात् सुतोद्भवम् आत्मानं भूषयाञ्चक्रुः वस्त्राकल्पाञ्जनादिभिः नवकुङ्कुमकिञ्जल्क मुखपङ्कजभूतयः बलिभिस्त्वरितं जग्मुः पृथुश्रोण्यश्चलत्कुचाः। गोप्यः सुमृष्टमणिकुण्डलनिष्ककण्ठ्यः चित्राम्बरापथिशिखाच्युतमाल्यवर्षाः नन्दालयं स्ववलया व्रतीर्विरेजुः व्यालोलकुण्डलपयोधरहारशोभाः ता आशिषप्रयुञ्जानाश्चिरं पाहीति बालके हरिद्राचूर्णतैलाद्भिः सिञ्चन्त्यो जनमुज्जगुः। अवाद्यन्ते विचित्राणि वादित्राणि महोत्सवे कृष्णे विश्वेश्वरेणन्ते नन्दस्य व्रजमागते गोपाः परस्परं हृष्टा दधिक्षीरघृताम्बुभिः आसिञ्चन्तो विलिम्पन्तो नवनीतैश्च चिक्षिपुः। नन्दो महामनास्तेभ्यो वासोऽलङ्कारगोधनं सूतमागधवन्दिभ्यो येन्ये विद्योपजीविनः तैसै कामैरदीनात्मा यथोचितमपूजयत् विष्णोराराधनार्थाय स्वपुत्रस्योदयाय च। रोहिणी च महाभागा नन्दगोपाभिनन्दिता व्यचरद्दिव्यवासस्रक् कण्ठाभरणभूषिता तत आरभ्य नन्दस्य व्रजः सर्वसमृद्धिमान् हरेर्निवासात्मगुणैर्रमा क्रीडम् अभून् नृप। गोपान् गोकुलरक्षायां निरूप्य मथुराङ्गतः नन्दः कंसस्य वार्षिक्यं करं दातुं कुरुद्वः। वसुदेवोपश्रुत्य भ्रातरं नन्दमागतं ज्ञात्वा दत्तकरं राज्ञेयौ तदवमोचनं तं दृष्ट्वा सहसोत्थाय देहप्राणम् इवागतं प्रीतः प्रियतमं दोर्भ्यां सस्वजे प्रेमविफलः पूजितः सुखमासीनः पृष्ट्वानामयम् आदृतः प्रसक्तदिः स्वात्मजयोरिदमाह विशाम्पते दिष्ट्या भ्रातः प्रवयस इदानीमप्रजस्यते प्रजाशायनवृत्तस्य प्रजा यत्समपद्यत दिष्ट्या संसारचक्रेऽस्मिन् वर्तमानः पुनर्भवः उपलब्धो भवानद्य दुर्लभं प्रियदर्शनं नैकत्रे प्रियसंवासः सुहृदां चित्रकर्मणाम् ओगेन व्यूह्यमानानां प्लवानां स्रोतसो यथा कच्चित् पशव्यं निरुजं भूर्यम्बुतृणवीरुधं बृहद्वनं तदधुना यत्रासेतं सुहृद्वृतः भ्रातर्मम सुतः कच्चिन्मात्रा सह भवद्व्रजे तातं भवन्तं मन्वानो भवद्भ्याम् उपलालितः पुंसस्त्रिवर्गो विहितः सुहृदो ह्यनुभावितः न तेषु क्लिश्यमानेषु त्रिवर्गोऽर्थाय कल्पते। श्रीनन्द उवाच अहो ते देवकीपुत्रा कंसेन बहवो हताः एका विशिष्टा वरजा कन्या सापि दिवङ्गता नूनं ह्यदृष्टनिष्ठोऽयम् अदृष्टपरमो जनः अदृष्टमात्मनस्तत्त्वं यो वेद न स मुह्यति। श्रीवसुदेव उवाच करो वै वार्षिको दत्तो राज्ञे दृष्टा वयं च वः नेहस्थेयं बहुतिथं सन्त्युत्पाताश्च गोकुले। श्रीशुक उवाच इति नन्दादयो गोपाः प्रोक्तास्ते शौरिणा ययुः अनोभिरनुरुत्युक्तैः तम् अनुज्ञाप्य गोकुलम् इति नन्दादयो गोपाः प्रोक्तास्ते शौरिणा ययुः अनोभिरनुरुत्युक्तैः तम् अनुज्ञाप्य गोकुलम्। हरिः ओम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पञ्चमोऽध्यायः। सर्वं श्रीकृष्णार्पणमस्तु।